भक्तप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ॐ शिवाय नमः, ॐ महेश्वराय नमः, ॐ शम्भवे नमः, ॐ विनायिने नमः, ॐ श्रीशेखराय नमः, ॐ वामदेवाय नमः, ॐ विरूपाक्षाय नमः, ॐ कपर्दिने नमः, ॐ नीललोहिताय नमः, ॐ शङ्कराय नमः, ॐ कुलवनये नमः, ॐ खट्वाङ्गिने नमः, ॐ विष्णुवल्लभाय नमः, ॐ श्रीविष्टाय नमः, ॐ अम्बिकानाथाय नमः, ॐ श्रीकण्ठाय नमः, ॐ भक्तवत्सलाय नमः, ॐ भवाय नमः, ॐ सर्वाय नमः, ॐ लोकेशाय नमः, ॐ श्रीकण्ठाय नमः, ॐ शिवप्रियाय नमः, ॐ उग्राय नमः, ॐ कपालिने नमः, ॐ कामारये नमः, ॐ अन्धकासुरसूदनाय नमः, ॐ शान्ताय नमः, ॐ कैलासवासिने नमः, ॐ कवचिने नमः, ॐ कठोराय नमः, त्रिपुरान्तकाय नमः, ॐ वृषङ्गाय नमः, ॐ वृषभारूढाय नमः, ॐ भस्मोद्धूलितविग्रहाय नमः, ॐ सामप्रियाय नमः, ॐ स्वरमयाय नमः, ॐ त्रिमूर्तये नमः, ॐ अनीश्वराय नमः, ॐ सर्वज्ञाय नमः, ॐ परमात्मने नमः, ॐ सोम सूर्य अग्निलोचनाय नमः, ॐ हविषे नमः, ॐ यज्ञमयाय नमः, ॐ सोमाय नमः, ॐ पञ्चवक्त्राय नमः, ॐ सदाशिवाय नमः, ॐ विश्वेश्वराय नमः, ॐ वीरभद्राय नमः, ॐ गणनाथाय नमः, प्रजापतये नमः, ॐ हिरण्यरेतसे नमः, ॐ दुर्धर्षाय नमः, ॐ गिरीशाय नमः, ॐ गिरीशाय नमः, ॐ अनघाय नमः, ॐ भुजङ्गभूषणाय नमः, ॐ भर्गाय नमः, ॐ गिरिधन्वने नमः, ॐ गिरिप्रियाय नमः, ॐ कृत्तिवाससे नमः, ॐ पुरातनाय नमः, ॐ भगवते नमः, ॐ प्रमथाधिपाय नमः, जयाय नमः, ॐ सूक्ष्मतनवे नमः, ॐ जगद्व्यापिने नमः, ॐ जगद्गुरवे नमः, ॐ व्योमकेशाय नमः, ॐ महासेनजनकाय नमः, ॐ चारुविक्रमाय नमः, ॐ रुद्राय नमः, ॐ भूतपतये नमः, ॐ स्थानवे नमः, ॐ दिगम्बराय नमः, ॐ अष्टमूर्तये नमः, ॐ सात्विकाय नमः, ॐ शुद्ध त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते तत्त्वपि विरिञ्चि प्रभृतयः यदालोक्य औत्सुक्यात् अमरललना यान्ति मनसा तपोभिसृष्टाता अतिदीर्घसायुज्यपदवी। ॐ इत्युपोदण्डपुष्पेषु पाशाङ्कुशकरद्वयम् उद्यत्सूर्यनिभां देवी ध्याये त्रिपुरसुन्दरी काली काली महाकाली कालिके पापनाशिनी काली कराली निःक्रान्ते कालिके त्वां नमोऽस्तुते। अद्भुतजातहस्ताम् अपरिङ्गामोदसौभाग्याम् करुणामधुरे अभिनवकुलसुन्दरीं वन्दे पराभक्तालिकायै कालिकाम्बिका कामाक्षि परदेवतायै नमः। समस्तपराधक्षमार्थं सर्वमङ्गलप्राप्त्यर्थमनन्तमयः घृतवती दीपं सन्दर्शयामि। Very happy you came. समन्दहसितेक्षणां शतचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम् माणिक्यवीणाम् उपनालयन्तीं मदालसां मञ्जुलवाग्विलासां माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोर्णते कुङ्कुमरागशोणे कुण्ड्रेक्षुपाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदेकमातः। माता मरकतश्यामा मातङ्गी मदशालिनी कुर्यात् कटाक्षं कल्याणी कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्फलद्युते जय सङ्गीतरसिके जय लीला सुखप्रिये। ॐ ऐं ह्रीं श्रीं परमानन्दलहर्यै नमः। ॐ ऐं ह्रीं श्रीं परचैतन्यदीपिकायै नमः। ह्रीं ह्रीं श्रीं स्वयं प्रकाशकिरणायै नमः। ह्रीं ह्रीं श्रीं नित्य वैभवशालिन्यै नमः। ॐ ऐं ह्रीं श्रीं शुद्ध जबलाखण्ड सत्य कालात्मरूपिण्यै नमः। ॐ ऐं ह्रीं श्रीं आधिपत्यान्तरहितायै नमः। ॐ ऐं ह्रीं श्रीं महामायाविलासिन्यै नमः। ॐ ऐं ह्रीं श्रीं गुणत्रयपरिच्छेत्र्यै नमः। ॐ ऐं ह्रीं श्रीं सर्वतत्त्वप्रकाशिन्यै नमः। ॐ ऐं ह्रीं श्रीं स्त्रीपुंसा भावरसिकायै नमः। ॐ ऐं ह्रीं श्रीं जगत्सर्गादिलम्पटायै नमः। ॐ ऐं ह्रीं श्रीं अशेष नाम रूपादिभेदच्छेद रविप्रभायै नमः। ॐ ऐं ह्रीं श्रीं अनादि वासनारूपायै नमः। ॐ ऐं ह्रीं श्रीं वासनोद्यप्रपञ्चिकायै नमः। ॐ ऐं ह्रीं श्रीं प्रपञ्चपुष्पप्रौढायै नमः। ॐ ऐं ह्रीं श्रीं चराचर जगन्मय्यै नमः। ॐ ऐं ह्रीं श्रीं समस्त जगदाधारायै देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. What I feel is that at this point of time, I would rather take up the first 5 to 7 minutes if whoever wants to have any question towards whatever they have seen me or what you think that you want to question me. After that questionnaire or interaction, probably it would make sense I speak for another 10-15 minutes. Do you have anything to ask me? Children, do you have anything to ask? Like you come to temples, anything about dharma, anything about Hinduism, the questions that you want to post to your parents, you can post me. Let me try if I can withstand your questions.